गुरुवायुवंशे पुरसञ्जगत शिवेन वलिधात्वागिरिजाच्छावदामसे यथा नः सर्वमिज्जगदयक्ष्मगं सुमना असुतो अध्यमोदितरिभक्ता प्रथमोदयेभ्योऽभिषगो अनेकश्च सर्वाश्च भयं सर्वाश्च यादधान्यः असौ यस्ताम्रो अरुण उदमप्रस्तु मङ्गलः ये चेवागं रुद्रा अभितो दिक्षस्थिताः सहस्रशो वै क्रीडयेमहे असव्यवसर्पतिनीलग्रीवो विलोहितः उदैनं गोपा अदृशन्पदहार्यः उदैनं विश्वभूतानि सदृष्टो प्रयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेरुषे अभो ये अस्य सत्त्वानो हस्तेभ्यो करन् नमः प्रमुञ्चधन्वनस्तमुभयो रात्र्योर्ज्याम् याश्चते हस्तैशवः पराता भगवो अवदत्यदुस्तमं सहस्राक्षुषिते शल्यानाम् मुखा शिवो नः सुमना भव विद्यन्तरक्तपर्दिनो विशल्यो मानवानो भूता अनेशन्तस्ते जलहाभुरस्य विषङ्गतिः याते निर्मेरुष्टमहस्ते बभूवते जनो तयास्मान् विश्वधस्मयक्ष्मया परिपूजा नमस्ते अस्वायुधाय नाददाय दृष्टवे उभाभ्याम् उदते नमो बाहुभ्याम् त्वमधन्वने परिते धन्वनो हेतिरस्मान् विश्वतः अभो ये हृदिस्तवारे अस्मन्निगृहीतो नमस्ते अस्तु